श्री श्री गायत्री जगन्माता परब्रह्मस्वरूपिणी परमार्थप्रदा जप्या ब्रह्मतेजोविवर्धिनी ब्रह्मास्त्ररूपिणी भव्या त्रिकालध्येयरूपिणी त्रिमूर्तिरूपा सर्वज्ञा वेदमातामनोन्मणि बालिका तरुणी वृद्धा सूर्यमण्डलवासिनी मन्देहदानवध्वंसकारिणी सर्वकारणा हंसारूढा वृषारूढा गरुडारोहिणी शुभा षट् शुद्धा पञ्चशीर्षा त्रिलोचना त्रिवेदरूपा त्रिविदा त्रिवर्गफलदायिनी दशहस्ता चन्द्रवर्णा विश्वामित्रवरप्रदा दशायुधरा नित्या सन्तुष्टा ब्रह्मपूजिता आदिशक्तिर्महाद्विद्या शुशुम्नाख्या सरस्वती चतुर्विंशच्चक्षराज्ञा सावित्रीसत्यवत्सला सन्ध्या रात्रिप्रभाताख्या साङ्ख्यायनकुलोद्भवा सर्वेश्वरी सर्वविद्या सर्वमन्त्रादिरव्यया शुद्धवस्त्रा शुद्धविद्या शुक्लमाल्यानुलेपना सुरसिन्धुसमासौम्या ब्रह्मलोकनिवासिनी प्रणवप्रतिपाद्यार्था प्रणदोद्धरणक्षमा जलाञ्जली जलगर्भा जलप्रिया जला स्वाहा स्वदा सुधासंस्ताश्रौषड्वक्रिया सुरभीषोडशकला मुनिबृन्दनिषेविता यज्ञप्रिया यज्ञमूर्ति सुवाज्यस्वरूपिणी अक्षमालधरा चाक्षमाला संस्थाक्षराकृतिः मधुच्छन्द्रऋषिप्रीता स्वच्छन्दा छन्दसाम्निधिः अङ्गुलीपर्वसंस्थाना चतुर्विंशतिमुद्रिका ब्रह्ममूर्तिरुद्रशिखा सहस्रपरमाम्बिका विष्णुहृद्गा चाग्निमुखी शतमद्या दशावरा सहस्रदलपद्मस्ता हंसरूपा निरञ्जना चराचरस्ता चतुरा सूर्यकोटिसमप्रभा पञ्चवर्णमुखी धात्रे चन्द्रकोटिशुचिस्मिता महामायाविचित्राङ्गी मायाबीजनिवासिनी सर्वयन्त्रात्मिका सर्वतन्त्ररूपा जगद्दिता मर्यादापालिका मान्या महामन्त्रफलप्रदा इत्यष्टोत्तरनामानि गायत्र्या प्रोक्तवान् मुनिः येतदष्टोत्तरशतं नित्यं भक्तियुतः शुचिः त्रिसन्ध्यं यः पठेत् सर्वमन्त्रसिद्धिमवाप्नुयात् इति श्रीवसिष्ठप्रोक्त श्रीगायत्र्यष्टोत्तरशतनामस्तोत्रम्